ॐ शुक्लाम्भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानां एकदन्तमुपास्महे। ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणस्पद आनशृण्वन्नोतिभिः सीदसाधनम्। ॐ श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीनामवित्र्यवतु। श्रीमहासरस्वत्यै नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः। गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ नमो भगवते रुद्राय। ॐ भद्रं कर्णेभिः शृणुयाम देवाः, भद्रं पश्येमाक्षभिर्यजत्राः, स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यसेम देवहितैयदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। अधातः पञ्चाङ्गरुद्राणान्यासपूर्वकं जपहोमार्चनाभिषेकविधिं या आक्ष्यास्यामः। हरिः ॐ। ओङ्कारमन्तसंयुक्तं नित्यं ध्यायन्ति योगिनः, कामदं मोक्षदं तस्मै ओङ्काराय नमो नमः। नमस्ते देवदैवेश नमस्ते परमेश्वर, नमस्ते वृषभारूढनकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ नमस्ते रुद्रमन्यव उतो तैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः। या तैषः शिवतमा शिवं बभूवते धनुः, शिवा शरव्याया तव तया नो रुद्रमृडया। ॐ नमो भगवते रुद्राय। ॐ पूर्वाङ्गरुद्राय नमः। महादेवं महात्मानं महापातकनाशनं महापापहरं वन्दे मकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ निधनपतये नमः। निधनपदान्तिकाय नमः। ऊर्ध्वाय नमः। ऊर्ध्वलिङ्गाय नमः। हिरण्याय नमः। हिरण्यलिङ्गाय नमः। सुवर्णाय नमः। सुवर्णलिङ्गाय नमः। दिव्याय नमः। दिव्यलिङ्गाय नमः। भवाय नमः। भवलिङ्गाय नमः। सर्वाय नमः। सर्वलिङ्गाय नमः। शिवाय नमः। शिवलिङ्गाय नमः। ज्वलाय नमः। ज्वललिङ्गाय नमः। आत्माय नमः। आत्मलिङ्गाय नमः। परमाय नमः। परमलिङ्गाय नमः। एतः सोमस्य सूर्यस्य सर्वलिङ्गस्थापयति पाणिमन्त्रं पवित्रम्। ॐ नमो भगवते रुद्राय। ॐ दक्षिणाङ्गरुद्राय नमः। शिवं शान्तं जगन्नाथं लोकानुग्रहकारणं, शिवमेकं परं वन्दे शिकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ शिं अपैतु मृत्युरमृतन्न आगन् वैवस्वतो नो अभयं कृणोतु। पर्णं वनस्पतेरिवाविनस्य यथागुं रयस्य च तान्नस्य श्रीपतिः। ॐ नमो भगवते रुद्राय। शिं ॐ पश्चिमाङ्गरुद्राय नमः। वाहनं वृषभो यस्य वासुकी कण्ठभूषणं, वामे शक्तिधरं वन्दे वकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ वां प्राणानां ग्रन्थिरसिरुद्रोमापि शान्तकः, तेनान्नेन आप्यायस्व। नमो रुद्राय विष्णवे मृत्युर्मे पाहि। ॐ नमो भगवते रुद्राय। वां ॐ उत्तराङ्गरुद्राय नमः। यत्र कुत्र स्थितं देवं सर्वव्यापिनमीश्वरं,
यन्लिङ्गं पूजये नित्यं यकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ यं यो रुद्रो अग्नौ यो अप्सु य पोषतीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु। ॐ नमो भगवते रुद्राय यं ॐ ऊर्ध्वाङ्गरुद्राय नमः। ॐ भूर्भुवस्सुवः ॐ नं तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रप्रचोदयात्। संवर्ताग्नितटिप्रदीप्तकनकप्रस्पद्धितेजोमयं गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अद्देन्दुत्तितिलोलपिङ्गलजटाभारप्रबद्धोरगं वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं सूरिणः। ॐ नमो भगवते रुद्राय नम ॐ पूर्वमुखाय नमः। ॐ भूर्भुवस्सुवः ॐ मम अघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। कालाप्रभ्रवराञ्जनद्युतिनिभं व्यावृत्तपिङ्गेक्षणं कर्णोद्भासितभोगिमस्तकमणिप्रोद्गीर्णदंशाङ्कुरं सर्पप्रोतकपालसुक्तिसकलव्याकीर्णसच्चेखरं वन्दे दक्षिणमीश्वरस्य कुटिलभ्रूभङ्गरौद्रं मुखम्। ॐ नमो भगवते रुद्राय मम ॐ दक्षिणाङ्गमुखाय नमः। ॐ दक्षिणमुखाय नमः। ॐ भूर्भुवस्सुवः ॐ सिं सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवेनातिभवे भवस्वमां भवोद्भवाय नमः। प्रालेयाचलमिन्दुकुन्दधवलं गोक्षीरफेनप्रभं भस्माभ्यक्तमनङ्गदेहदहनज्वालावलीलोचनं ब्रह्मेन्द्रादिमरुद्गणैस्तुतिपदैरभ्यर्चितं योगिभिः वन्देऽहं सकलङ्कलङ्करहितं स्थाणोर्मुखं पश्चिमम्। ॐ नमो भगवते रुद्राय सिं ॐ पश्चिममुखाय नमः। ॐ भूर्भुवस्सुवः ॐ वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकिरणाय नमो बलविकिरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः। गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुगण्डस्थलं भ्रूविक्षेपकटाक्षवीक्षणः संसक्तकरुणोत्पलं स्निग्धं बिम्बफलाधरं प्रहसितं नीलालकालङ्कृतं वन्दे पूर्णशशाङ्कमण्डलनिभं वक्त्रं हरस्योत्तरम्। ॐ नमो भगवते रुद्राय वां ॐ उत्तरमुखाय नमः। ॐ भूर्भुवस्सुवः ॐ यं ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। व्यक्ताव्यक्तगुणेतरं परतरं षट्त्रिंशतत्त्वात्मकं तस्मादुत्तमतत्त्वमक्षरमिति ध्येयं सदा योगिभिः। ओङ्कारादिसमस्तमन्त्रजनकं सूक्ष्मादिसूक्ष्मं परं शान्तं पञ्चममीश्वरस्य वदनं खव्यापि तेजोमयम्। ॐ नमो भगवते रुद्राय यं ॐ ऊर्ध्वमुखाय नमः। पूर्वे पशुपतिः पातु दक्षिणे पातु शङ्करः पश्चिमे पातु विश्वेशो नीलकण्ठस्तदोत्तरे ऐशान्यां पातु मां शर्वो ह्याग्नेय्यां पार्वतीपतिः नैऋत्यां पातु मां रुद्रो वायव्यान्नीललोहितः ऊर्ध्वे त्रिलोचनः पातु अधरायां महेश्वरः एताभ्यो दशदिग्भ्यस्तु सर्वतः पातु शङ्करः नारुद्रो रुद्रमर्चयेतु न्यासपूर्वकं जपहोमार्चनाभिषेकविधिं व्याख्यास्यामः। या ते रुद्रशिवा तनूरघोरा पापकाशिनीं तया नस्तनुवासन्तमया गिरिशन्ताभिशाकसीं शिखायै नमः। अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधिं तेषागुं सहस्रयोजने वधन्वानि तन्मसीं शिरसे नमः। सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषागुं सहस्रयोजने वदन्वानि तन्मसीं ललाटाय नमः। अगुंसस्सुषद्वसुरन्तरिक्षसद्धोता भेदिसदधिर्धुरो न सतु
नृसद्वरसदुतसब्जो मसदब्जा गोजारुतजा अद्रिजारुतं बृहतु भ्रुवोर्मध्याय नमः त्रयम्बकै यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतातु नेत्राभ्या नमः नमस्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सोऽध्याय च सरस्याय च नमो नाध्याय च वैसन्ताय च कर्णाभ्या नमः मानस्तोके तनये मान आयुषिमानो गोषुमानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते नासिकाभ्या नमः अवतत्यदनुस्त्वगुं सहस्राक्षशतेषु धे विचीर्यशिल्याणां मुखा शिवो नः सुमना भव मुखाय नमः नीलग्रीवास्थितिकण्ठाः सर्वा अधः क्षमाचराः तेषागुं सहस्रयोजने वदन्वानि तन्मसि कण्ठाय नमः नीलग्रीवासितिकण्ठादिवगुं रुद्रा उपसृताः तेषागुं सहस्रयोजने वदन्वानि तन्मसि उपकण्ठाय नमः नमस्ते अस्त्वायुधाय नातताय दृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने बाहुभ्यां नमः याते हेतिर्मीदुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा उपबाहुभ्यां नमः परिणो रुद्रस्य हेतिर्वृणक्तु परित्वेषस्य धुर्मतिरघायोः अवस्थिरामगवद्यस्तनुष्वमीर्वस्तोकायतनयाय मृडया मणिबन्धाभ्या नमः एतेर्दानि प्रसरन्तु श्रुकावन्तो निशङ्किनः तेषागुं सहस्रयोजने वधन्वानि तन्मसि अस्ताभ्या नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः अङ्गुष्ठाभ्या नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतधमनाय नमो मनोन्मनाय नमः तज्जनेभ्या नमः अघोरेभ्योदघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्धरूपेभ्यः मध्यमाभ्या नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रप्रचोदयातु अनामिकाभ्या नमः ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो कनिष्ठिकाभ्या नमः नमो हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतयेऽम्बिकापतये उमापतये पशुपतये नमो नमः करतलकरपृष्ठाभ्या नमः नमो वक्किरिकेभ्यो देवानागुं हृदयेभ्यः हृदयाय नमः नमो गणेभ्यो गणपतिभ्यश्च वो नमः पृष्ठाय नमः नमस्तक्षभ्यो हृदकारेभ्यश्च वो नमः कक्षाभ्या नमः नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पतये नमः पार्श्वाभ्या नमः विद्यं धनुःकपर्दिनो विशल्यो बाणवागुम् उत अनेसन्नस्येषव आगुरस्य निसङ्गतिः जठराय नमः हिरण्यगर्भः समवर्तताग्रे भूतस्य जातपतिरेक आसीत् सदाधारपृथिवीं ध्यामुते मां कस्मै देवाय हविषा विधेमां नाभ्यै नमः मीडुष्टमशिवतमसि वो नः सुमना भव परमे वृक्ष आयुधन्निदाय कृत्यं वसान आचर पिनाकं बिभ्रदागहि कट्यै नमः ये भूतानामधिपतयो विसिकासक्कवर्धिनः तेषागुं सहस्रयोजने वदन्वानि तन्मसि गुह्याय नमः ये अन्नेषु विद्यन्ति पात्रेषु पिबतो जनानो तेषागुं सहस्रयोजने वदन्वानि तन्मसि अण्डाभ्या नमः सचिरा जातवेदा अक्षरं परमं पदं वेदानागुं शिरवुत्तमं जातवेदसे शिरसि माता ब्रह्मभूर्भुवस्सु वरो अपानाय नमः मानो महान्तमुतमानो अर्भकं मानभुक्षन्तमुतमानभुक्षितं
मानो वधे पितरं मोतमातरं प्रियामाणस्तनुवो रुद्ररीरिषः ऊरुभ्यां नमः एष ते रुद्रभागस्तञ्जुजस्वतेनावसेन परो मूजवतो ते ह्यवदधन्वा पिनाकास्तकृत्यवासा जानुभ्यां नमः एष ते रुद्रभागस्तञ्जुजस्वतेनावसेन परो मूजवतो ते ह्यवदधन्वा पिनाकहस्तकृत्तिवासाः जानुभ्यां नमः सगुं सृष्टसि सोमपा बाहुसिद्ध्योर्ध्वधन्वा प्रतिहिता विरस्ता बृहस्पते परिधीया रथेन रक्षोहा मित्रागुम् अपबाधमानः जङ्गाभ्यां नमः विश्वम्भूतं भुवनं चित्रं बहुधा जातं जायमानं च यतु सर्वो हेसरुद्रस्तस्मै रुद्राय नमो अस्तु गुल्पाभ्यां नमः ये पदां पतिरक्षय ऐलवृधा युव्युधः तेषागुं सहस्रयोजने वधन्वानि तन्मसि पादाभ्यां नमः अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषको अहीगुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः कवचाय नमः नमो भिल्मिने च कवचिने च नमस्रुताय शुश्रुतसेनाय च उपकवचाय नमः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अतो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः नेत्रत्वयाय वौषटो प्रमुञ्च तन्वनस्त्वमुपयोरात्रियोर्ध्यां याश्च ते हस्तैषवपराता भगवो वपा अस्त्राह्यपटो ययेतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्तिरे तेषागुं सहस्रयोजने वदन्वानि तन्मसि इति दिग्बन्धः ओ नमो भगवते रुद्रायेति नमस्कारान्यसेतु ॐ मूर्ध्न्यै नमः नं नासिकायै नमः ॐ ललाटाय नमः भं मुखाय नमः गं कण्ठाय नमः वं हृदयाय नमः तें दक्षिणहस्ताय नमः रुं वामहस्ताय नमः ध्राम्नाभ्यै नमः यं पादाभ्यां नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनातिभवे भवस्व मां भवोद्भवाय नमः पादाभ्यां नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकिरणाय नमो बलविकिरणाय नमो बलाय नमो फलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः ऊरुभ्यां नमः अघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः हृदयाय नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रप्रचोदयातु मुखाय नमः ईशानः सर्वविद्यानां यस्र सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो मूर्ध्न्ये नमः ॐ अस्य श्रीहंसगायत्री स्तोत्रमहामन्त्रस्य आत्मा ऋषिः परमा आत्मा देवता अव्यक्तगायत्री छन्दः हंसगायत्री प्रसादसिद्ध्यर्थे हंसगायत्री जपे विनियोगः ॐ हंसाम् अङ्गुष्ठाभ्य नमः हंसीं तज्जनेभ्य नमः हंसो मध्यमाभ्य नमः हंसैम् अनामिकाभ्य नमः हंसौं कनिष्ठिकाभ्य नमः हंसः करतलकरपृष्ठाभ्य नमः हंसां हृदयाय नमः हंसीं शिरसे स्वाहा हंसों शिखायै वषटो हंसैं कवचाय हुं हंसौं नेत्रत्रयाय वौषटो हंसः अस्त्राह्यपटो ॐ भूर्भुवस्सुवरो दिग्बन्धः गमागमस्तं गमनादिशून्यं चिद्रूपदीपं तिमिरापहारं पश्यामि ते सर्वजनान्तरस्तन्नमामि हंसं परमात्मरूपं देहो देवालयप्रोक्तो जीवो देवः सनातनः त्यजेदज्ञाननिर्माल्यं सोऽहं भावेन पूजयेतु हंस हंस परमहंसः सोऽहं हंसः सोऽहं हंसः हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयातु हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयातु हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयातु हंस हंसेति यो ब्रूयादहंसो नाम सदाशिवः एवं न्यासविधिं कृत्वा ततः सम्पुटमारभेत् ॐ भूर्भुवस्सुवः ॐ
त्रातारमिन्द्रमवितारमिन्द्रगुं हवे हवे सुहवगुं सूरमिन्द्रम् उवेणुचक्रं पुरुहूतमिन्द्रग्स्वस्ति नो मघवादात्विन्द्रः ॐ नमो भगवते रुद्राय ॐ पूर्वदिग्भागे इन्द्राय नमः ॐ भूर्भुवस्सुवः ॐ नं त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडो वयासि श्रेष्ठाः यजिष्ठो वह्नितमस्सोऽशुचानो विश्वाद्वेषागुंसि प्रमुग्ध्यस्मतो ॐ नमो भगवते रुद्राय नम ॐ आग्नेयदिग्भागे अग्नये नमः ॐ भूर्भुवस्सुवः ॐ स्वगन्नः पन्तामभयं कृणोतु यस्मिन्नक्षत्रे यमयेति राजा यस्मिन्नेनमभ्यसिञ्चन्त देवाः तदस्य चित्रगुं हविषा यजामा ॐ नमो भगवते रुद्राय ॐ दक्षिणदिग्भागे यमाय नमः ॐ भूर्भुवस्सुवः ॐ भं असुन्वन्तमयजमानमिच्छस्तेन स्येत्यान्तस्करस्यान्वेषी अन्यमस्मदिच्च सातयित्या नमो देवि निरुते तुभ्यमस्तु ॐ नमो भगवते रुद्राय भं ॐ निरुदिग्भागे निरुतये नमः ॐ भूर्भुवस्सुवः ॐ गं तत्त्वायामि ब्रह्मणा वन्दमानस्तदा स आस्ते यजमानो हविद्भिः अहेडमानो वरुणेह बोधृसगुं समान आयुप्रमोषीः ॐ नमो भगवते रुद्राय गं ॐ पश्चिमदिग्भागे वरुणाय नमः ॐ भूर्भुवस्सुवः ॐ वं आनो नियद्भिस्सतनेभिरध्वरं सहस्रणेभिरुपयाहि यज्ञं वायो अस्मिन् हविषिमादयस्व यूयं पात स्वस्तिभिः सदा नः ॐ नमो भगवते रुद्राय वं ॐ वायुवदिग्भागे वायवे नमः ॐ भूर्भुवस्सुवः ॐ ते वयगुं सोमव्रते तव मनस्तनोषु बिभ्रतः प्रजावन्तो असीमहि इन्द्राणी देवी सुभगा सुपत्नी ॐ नमो भगवते रुद्राय तें ॐ उत्तरदिग्भागे कुबेराय नमः ॐ भूर्भुवस्सुवः ॐ ऋं तमीशा आनञ्जगतस्तस्तु षष्पतिं धियञ्जन्मवसे होमये वयं पूषाणो यदा वेदसामसद्धृधे रक्षिता पायुरब्धस्वस्तये ॐ नमो भगवते रुद्राय ॐ ईशानदिग्भागे ईशानाय नमः ॐ भूर्भुवस्सुवः ॐ द्राम् अस्मे रुद्रा मेहना पर्वतासो उत्तरहत्ये वरहूतौ शजोषाः यः समसते स्तुवते धायि वज्र इन्द्रज्येष्ठा अस्माम् अवन्तु देवाः ॐ नमो भगवते रुद्राय द्राम् ॐ ऊर्ध्वदिग्भागे आकाशाय नमः ॐ भूर्भुवस्सुवः ॐ यं स्योना पृथिवी भवान् ऋक्षरा निवेशनीं यच्छानः सर्मसप्रदाः ॐ नमो भगवते रुद्राय यं ॐ अधोदिग्भागे पृथिव्यै नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च त्रातारमिन्द्रमवितारमिन्द्रगुं हवे हवे सुहवगुं सूरमिन्द्रम् उवेणुचक्रं पुरुहूतमिन्द्रग्स्वस्ति नो मघवादात्विन्द्रः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय ॐ पूर्वदिग्भागे ललाटस्थाने इन्द्राय नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडो वयासि श्रेष्ठाः यजिष्ठो वह्नितमस्सोऽशुचानो विश्वाद्वेषागुंसि प्रमुग्ध्यस्मतो नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय ॐ आग्नेयदिग्भागे नेत्रस्थाने अग्नये नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च
सुगन्नः पन्तामभयं कृणोतु यस्मिन्नक्षत्रे यमयेति राजा यस्मिन्नेनमभ्यषिञ्चन्त देवाः तदस्य चित्रगुं हविषाय जामां नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय ॐ दक्षिणदिग्भागे कर्णस्थाने यमाय नमः ॐ भूर्भुवस्सुवः ॐ भं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च असुन्वन्तमयजमानमिच्छस्तेन स्येत्यान्तस्करस्यान्वेषीम् अन्यमस्मदिच्च सातयित्या नमो देवि निवृते तुभ्यमस्तु नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय भं ॐ निवृतदिग्भागे मुखस्थाने निवृतये नमः ॐ भूर्भुवस्सुवः ॐ गं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च तत्त्वायामि ब्रह्मणा वन्दमानस्तदा स आस्ते यजमानो हविद्भिः अहेडमानो वरुणेह बोधृसगुं समान आयुप्रमोषीः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय गं ॐ पश्चिमदिग्भागे बाहुस्थाने वरुणाय नमः ॐ भूर्भुवस्सुवः ॐ वं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च आनो नियुद्भ्यस्यतनेभिरध्वरं सहस्रणेभिरुपयाहि यज्ञं वायो अस्मिन् हविषिमादयस्व योऽयं पात स्वस्तिभिः सदा नः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय वं ॐ वायवदिग्भागे नासिकास्थाने वायवे नमः ॐ भूर्भुवस्सुवः ॐ तें नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च वयगुं सोमव्रते तव मनस्तनोषु बिभ्रतः प्रजावन्तो अशीमहि इन्द्राणी देवी सुभगा सुपत्नी नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय तें ॐ उत्तरदिग्भागे जठरस्थाने कुबेराय नमः ॐ भूर्भुवस्सुवः ॐ ऋं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च तमेश आनञ्जगतस्तस्तु षष्पतिं धियं जन्ममवसे होमये वयं पूषाणो यदा वेदसामसद्धृधे रक्षिता पायुरदब्धस्वस्तये नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय ऋं ॐ ईशानदिग्भागे नाभिस्थाने ईशानाय नमः ॐ भूर्भुवस्सुवः ॐ द्रां नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च अस्मे रुद्रामेहना पर्वतासो वृत्रहत्ये वरहूतौ शजोषाः यः संसते स्तुवते धायि वज्र इन्द्रज्येष्ठा अस्माम् अवन्तु देवाः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय द्रां ॐ ऊर्ध्वदिग्भागे मूर्धस्थाने आकाशाय नमः ॐ भूर्भुवस्सुवः ॐ यं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च शोना पृथ्वीभवा नृक्षरा निवेशनीं यच्चानः शर्मशप्रदाः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय यं ॐ अधोदिग्भागे पादस्थाने पृथिव्यै नमः ॐ भूर्भुवस्सुवः ॐ अं विभूरसि प्रवाहनो रौद्रेणानीकेन पाहि मा आग्ने पिपुर्हि माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों शिखास्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ आं वह्निरसि हव्यवाहनो रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि माहि गुंसीः
ॐ नमो भगवते रुद्राय आम् ॐ भूर्भुवस्वरों शिरसि स्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ इं स्वात्रोषि प्रसेता रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि माहिगुंसीः ॐ नमो भगवते रुद्राय इं ॐ भूर्भुवस्वरो मोज्ञस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ईं तुदोषि विश्ववेदा रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि माहिगुंसीः ॐ नमो भगवते रुद्राय ईं ॐ भूर्भुवस्सुवरो ललाटस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ उसिगसि कवि रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि माहिगुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरो नेत्रस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ अङ्गारिरसि बम्बारि रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि माहिगुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरो कर्णस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ऋं अवस्युरसितुवस्वा रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि माहिगुंसीः ॐ नमो भगवते रुद्राय ऋं ॐ भूर्भुवस्सुवरो मुखस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ऋं स्यन्द्यूरसि मार्जालीयो रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि माहिगुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरो कण्ठस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ऋं सम्राडसि कृशानो रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि माहिगुंसीः ॐ नमो भगवते रुद्राय ऋं ॐ भूर्भुवस्सुवरो बाहुस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ऋं परिषद्योऽसि पवमानो रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि माहिगुंसीः ॐ नमो भगवते रुद्राय ऋं ॐ भूर्भुवस्सुवरो हृदयस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ये पृथक्वासिनवस्वा रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि माहिगुंसीः ॐ नमो भगवते रुद्राय ऐं ॐ भूर्भुवस्सुवरो नाभिस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ऐं असमृष्टोऽसि हव्यसूदो रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि माहिगुंसीः ॐ नमो भगवते रुद्राय ऐं ॐ भूर्भुवस्सुवरो कटिस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ऋतधामासि सुवज्ज्योति रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि माहिगुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरो मूरुस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ब्रह्मज्योतिरसि सुवद्धामा रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि माहिगुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरो जानुस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ अजो ओस्येकपात् रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि माहिगुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरो जङ्गास्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ अहिरसि बुध्नयो रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि माहिगुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरो पादस्थाने रुद्राय नमः त्वगस्तिगतैः सर्वपापैः प्रमुच्यते सर्वभूतेष्वपराजितो भवति ततो भूतप्रेतपिशाचबद्धब्रह्मराक्षसयक्षयमदूतशाकिनी डाकिनी अग्निसर्पस्वापदशत्रुतस्करज्वराद्युपद्रवजोपघाताः सर्वे ज्वलन्तं पश्यन्तु मां रक्षन्तु यजमानं रक्षन्तु सकुटुम्बानां रक्षन्तु सर्वान् महाजनान् रक्षन्तु मनो ज्योतिर्जुषदामाज्यं विच्छिन्नै यज्ञगुं समिमं दधातु या इष्टा वशसो निमुचश्चताः सन्ददामि हविषा घृतेन गुह्याय नमः अबो ओद्यग्निः समिधा जनानां प्रतिधेनुमिवायति मुषासं यः वा इव प्रवयामुज्जिहाना प्रभानवस्य स्रतेनाकमच्चां नाभ्यै नमः अग्निर्मूर्धा दिवः ककुत्पतिपृथिव्या अयम् अपागुं रेतागुं सिजिन्वतीं हृदयाय नमः मूर्धानन्दिवो अरतिं पृथिव्या वै ईश्वानरमृताय जातमग्निं
कविगुं सम्राजमदितिं जनानामासन्नापात्रं जनयन्त देवाः कण्ठाय नमः मर्माणि ते वर्मभिश्चादयामि सोमस्त्वा राजामृतेनाभिवस्ताम् उरोर्वरीयो वरिवस्ते अस्तु जयन्तं त्वामनुमदन्तु देवाः मुखाय नमः जातवेदा यदि वा पावकोऽसि वैश्वानरो यदि वा वैद्युतोऽसि सम्प्रजाभ्यो यजमानाय लोकम् ऊर्जं पुष्ट्यं ददद्भ्यावस्वा शिरसे नमः ब्रह्मा आत्मन् वदसृजतां तदकामयतां समात्मनापद्येति आत्मन्नात्मन्नित्यामन्त्रयतां तस्मै दशमगुं हूतप्रत्यशृणोतु स दशहूतो भवतु दशहूतो ह वै नामैषः तं वा एतं दशहूतगुं सन्तं दशहूतेत्याचक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्नित्यामन्त्रयतां तस्मै सप्तमगुं हूतप्रत्यशृणोतु स सप्तहूतो भवतु सप्तहूतो ह वै नामैषः तं वा एतगुं सप्तहूतगुं सन्तं सप्तहूतेत्याचक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्नित्यामन्त्रयतां तस्मै षष्ठगुं हूतप्रत्यशृणोतु स षड्ढूतो भवतु षड्ढूतो ह वै नामैषः तं वा एतगुं षड्ढूतगुं सन्तं षड्ढूतेत्याचक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्नित्यामन्त्रयतां तस्मै पञ्चमगुं हूतप्रत्यशृणोतु स पञ्चहूतो भवतु पञ्चहूतो ह वै नामैषः तं वा एतं पञ्चहूतगुं सन्तं पञ्चहूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्नित्यामन्त्रयतां तस्मै चतुर्दगुं हूतप्रत्यशृणोतु स चतुर्हूतो भवतु चतुर्हूतो ह वै नामैषः तं वा एतं चतुर्हूतगुं सन्तं चतुर्हूतेत्याचक्षते परोक्षेण परोक्षप्रियाय वहि देवाः तमब्रवीतु त्वं वै मे नेदिष्टगुं हूतप्रत्यस्रौषीः त्वयैनानाख्यातार इति तस्मान्नु हैनागश्चतुर्हूतार इत्याचक्षते तस्मा शुश्रूषपुत्रा नागुं हृद्यतमः नेदिष्ठो हृद्यतमः नेदिष्ठो ब्रह्मणो भवति य एवं वेद आत्मने नमः येनेदं भूतं भुवनं भविष्यत् परिगृहीतमृतेन सर्वं येन यज्ञस्त्रायते सप्तहोता तन्मे मनस्सिव सङ्कल्पमस्तु येन कर्माणि प्रचरन्ति धीरा यतो वाचा मनसा चारुयन्ति यः संयतमनुसयन्ति प्रायणस्तन्मे मनस्सिव सङ्कल्पमस्तु येन कर्माण्यपशो मनीषिणो यज्ञे कृण्वन्ति विदधेषु धीराः यदपूर्वै यक्षमन्तः प्रजानां तन्मे मनस्सिव सङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो ददश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरुते किञ्चन कर्म क्रियते तन्मे मनस्सिव सङ्कल्पमस्तु सुषारदिरस्वानि वयन्मनुष्या आन्ने नीयतेभिसुभिर्वाजिन इव हृत्प्रतिष्ठं यदजिरञ्जिविष्टं तन्मे मनस्सिव सङ्कल्पमस्तु यस्मिन् ऋषसामययोगुंसि यस्मिन् प्रतिष्ठारदनाभाविवाराः यस्मिग्गश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनस्सिव सङ्कल्पमस्तु यदत्र षष्ठं त्रिशतगुं सुवीरैर्यज्ञस्य गुह्यन्नवनाभमाय्यं दश पञ्चत्रिगुंशतै यत्परञ्च तन्मे मनस्सिव सङ्कल्पमस्तु यज्जाग्रतो दूरमुदैति दैवं तदु सुप्तस्य तदैवैति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनस्सिव सङ्कल्पमस्तु येनेदं विश्वं जगतो बभूव ये देवापि महतो जातवेदाः तदेवाग्निस्तमसो ज्योतिरेकं तन्मे मनस्सिव सङ्कल्पमस्तु येन द्यौ पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च येनेदं जगद्व्याप्तं प्रजानां तन्मे मनस्सिव सङ्कल्पमस्तु ये मनोहृदये च देवा ये दिव्या आपो ये सूर्यरश्मिः
ते श्रोत्रे चक्षुषि सञ्चरन्तं तन्मे मनस्शिवसङ्कल्पमस्तु अचिन्त्यञ्च प्रमेयञ्च व्यक्ताव्यक्तपरञ्च यत् सूक्ष्मतरं ज्ञेयं तन्मे मनस्शिवसङ्कल्पमस्तु एकादशशतं च सहस्रं चायुतं च नुयुतं च प्रयुतं चाद्भुतं च निर्बुधं च तन्मे मनस्शिवसङ्कल्पमस्तु ये पञ्चदशशतकं सहस्रमयुतं यद्बुधं च ते अग्निसित्तेष्टकास्तकं शरीरं तन्मे मनस्शिवसङ्कल्पमस्तु वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् यस्य योनिं परिपश्यन्ति धीरास्तन्मे मनस्शिवसङ्कल्पमस्तु यस्त्यैतं धीरा पुनन्ति कवयो ब्रह्माणमेतं त्वा वृणुतुमिन्धुम् स्थावरं जङ्गमं द्यौराकाशं तन्मे मनस्शिवसङ्कल्पमस्तु परात् परतरं चैव यत्पराश्चैव यत्परं यत्परात् परतो ज्ञेयं तन्मे मनस्शिवसङ्कल्पमस्तु परात् परतरो ब्रह्मा तत्परात् परतो हरिः तत्परात् परतो दीजस्तन्मे मनस्शिवसङ्कल्पमस्तु या वेदादिषु गायत्री सर्वव्यापी महेश्वरी ऋग्यजुः सामाधर्वश्च तन्मे मनस्शिवसङ्कल्पमस्तु ऋग्यजुः सामाधर्वश्च तन्मे मनस्शिवसङ्कल्पमस्तु यो वै देवं महादेवं प्रयतः प्रणवः यः सर्वे सर्ववेदैश्च तन्मे मनस्शिवसङ्कल्पमस्तु प्रयतः प्रणवोङ्कारं प्रणवं पुरुषोत्तमम् ओङ्कारं प्रणवात्मानं तन्मे मनस्शिवसङ्कल्पमस्तु योऽसौ सर्वेषु वेदेषु पठ्यते ह्यज ईश्वरः अकायो निर्गुणो ह्यात्मा तन्मे मनस्शिवसङ्कल्पमस्तु गोभिर्जुष्टं धनेन ह्यायुषा च बलेन च प्रजया पशुभिः पुष्कराक्षं तन्मे मनस्शिवसङ्कल्पमस्तु त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतात् तन्मे मनस्शिवसङ्कल्पमस्तु कैलासशिखरे रम्ये शङ्करस्य शिवालये देवतास्तत्र मोदन्ते तन्मे मनस्शिवसङ्कल्पमस्तु कैलासशिखरावासं हिमवद्गिरिकन्यकां नीलकण्ठं त्रिनेत्रं च तन्मे मनस्शिवसङ्कल्पमस्तु विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्तवत विश्वतस्पातु सम्बाहुभ्यान्नमति सम्पतत्रयध्या वा पृथिवी जनयन् देव एकस्तन्मे मनस्शिवसङ्कल्पमस्तु चतुरो वेदानदीयेत सर्वशास्त्रमयं विदुः इतिहासपुराणान् तन्मे मनस्शिवसङ्कल्पमस्तु मानस्तोके तनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो बधिर्हविष्मन्तो नमसा विधेमते तन्मे मनस्शिवसङ्कल्पमस्तु मानो महान्तमुतमानो अर्भकं मानवुक्षन्तमुतमानवुक्षितम् मानो वधे पितरं मोतमातरं प्रिया मानस्तनुवो रुद्धरीर्षस्तन्मे मनस्शिवसङ्कल्पमस्तु ऋतगुं सत्यं परं ब्रह्मपुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमस्तन्मे मनस्शिवसङ्कल्पमस्तु कद्रुद्राय प्रचेतसे मीडुष्टमाय तव्यसे ओचेमचन्तमगुं हृदे सर्वो हि रुद्रस्तस्मै रुद्राय नमो अस्तु तन्मे मनस्शिवसङ्कल्पमस्तु ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरुचो वेन आबः स बुद्ध्या उपमा अश्च विष्ठा सतश्च योनिमसतश्च विवस्तन्मे मनस्शिवसङ्कल्पमस्तु यः प्राणतो निमिषतो महित्वैकयद्राजा जगतो बभूव ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम तन्मे मनस्शिवसङ्कल्पमस्तु या आत्मदा बलदा यस्य विश्वोपासते पतितयस्य देवाः यस्य छायामृतै यस्य मृत्युः कस्मै देवाय हविषा विधेम तन्मे मनस्शिवसङ्कल्पमस्तु यो रुद्रो अग्नौ यो अप्सु यवोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै यो रुद्रो अग्नौ यो अप्सुरोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनस्शिवसङ्कल्पमस्तु गन्धद्वारां दुरादर्शा नित्यपुष्टाङ्करीषिणीं ईश्वर्युगुं सर्वभूतानां तामयोपह्वये श्रियं तन्मे मनस्शिवसङ्कल्पमस्तु नमकञ्चमकञ्चैव पुरुषोक्तं च यद्विदुः महादेवं च तत्तुल्यं तन्मे मनस्शिवसङ्कल्पमस्तु
यैदगुं शिवसङ्कल्पगुं सदा ध्यायन्ति ब्राह्मणाः ते परं मोक्षं गमिष्यन्ति तन्मे मनः शिवसङ्कल्पमस्तु। ॐ नमो भगवते रुद्राय शिवसङ्कल्पगुं हृदयाय नमः। ॐ सहस्रशीरुषा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतयच्च भव्यम् उतामृतत्तस्येशानः यदन्नेनातिरोहति एतावानस्य महिमा अतो जायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वोदयत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं ह्यक्रामतु शासनानशने अभि तस्माद्विराडजायतां विराजो अधिपूरुषः स जातो अत्यरिच्यतां पश्चाद्भूमिमधो पुरः यत्पुरुषेण हविषा देवायज्ञमतन्वतां वसन्तो अस्यासीदाज्यं ग्रेस्मयद्मस्य रद्धभिः सप्तास्यासन् परिदयः त्रिसप्तसमिधकृताः देवायज्ञं तन्वानाः अबध्नन् पुरुषं पशुं तैयज्ञं वरेषि प्रोक्षन्नो पुरुषं जातमग्रतः तेन देवा अयजन्तां साध्या ऋषयश्च ये तस्माद्यज्ञाः सर्वहुतः संवृतं वृषदाज्यं पशुगुस्तागुश्चक्रे वायुव्यानम् आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञाः सर्वहुतः वृषः सामानि जज्ञिरे चन्दागुंसि जज्ञिरे तस्मात् यजुस्तस्मादजायतां तस्मादस्वा अजायन्ताम् एके चोभयादतः गावो हजज्ञिरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं व्यददुः कथिताभ्यकल्पयन् मुखं किमस्य कौ बाहु कावूरूपाधा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरू तदस्य द्वैस्यः पद्यागुं शूद्रो अजायतां चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायतां मुखादिन्दश्चाग्निश्च प्राणाद्वायुरजायतां नाभ्या आसीदन्तरिक्षं शीर्ष्णोऽध्यौ समवर्ततां पद्भ्यां भूमिर्दिशस्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता पुरस्ताद्यमुदा जहारां चक्रप्रविद्वान् प्रदिशस्ततस्रः तमेवं विद्वानमृतः भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् तेह नाकं महिमानः सचन्ते यत्र पूर्वे साध्या सन्ति देवाः। ॐ नमो भगवते रुद्राय पुरुषोक्तगुं शिरसे स्वाहा। ॐ अद्य सम्भूतपृथिव्यैर्साश्च विश्वकर्मणः संवर्तताधीं तस्य त्वष्ठा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजालमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृतः भवति नान्यः पन्था विद्यते यनायां प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यः तपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे ह्रीश्चते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अस्मिनव्यात्तम् इष्टं मनिषाणाम् अमुं मनिषाणां सर्वं मनिषाणाम्। ॐ नमो भगवते रुद्राय उत्तरनारायणगुंसिखायै वषटु आशुशिशाणो वृषभो न युग्मो घना घनः क्षोभनर्षर्षणीनां सङ्क्रन्दनो निमिष एकवीरस्य तगुं सेना अजयः साकमिन्द्रः
संक्रन्धनेन निमिषेण दृष्टुना युत्कारेण दुश्चवनेन दृष्टुना तदिन्द्रेण जयतसः सहद्वैयुधो नरहिषु हस्तेन वृष्णा सैषु हस्तैः सनिसङ्गिभिर्वसै स्रग्गुस्रष्टा सयुध इन्द्रो गणेन सगुं स्रष्टस्य स्वमपा बाहुषद्यूर्ध्वधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीयारदेन रक्षोहामित्रागुम् अपबाधमानः प्रभञ्जन् सेना प्रमृणो युधा जयन्नस्माकमेध्यवितारधानां गोत्रभिदं गोविदं वज्रबाहुं जयन्तमग्नप्रमुणन्तमोजसां युमगुं स जाता अनुवीरयद्वमिन्द्रगुं सकायोऽनुसगुं रवद्भं बलविज्ञायस्तविरप्रवीरः सहस्वान् वाजी सह मानवुग्रः अभिवीरो अभिसत्त्वा सहोजा जयेत्रमिन्द्रदमातिष्ठगोवितो अभिगोत्राणि सहसा गाहमानो दायो वीरस्य तमन्युरिन्द्रः दुश्चवनपृतनाषाढयुध्योऽस्माकगुं सेना अवतु प्रयुस्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा यज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो यन्त्वग्रे इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानां मरुतागुं शर्दवुग्रम् महामनसां भुवनच्यवानां घोषो देवानां जयतामुदस्तातु अस्माकमिन्द्रः समृतेषु स्वस्माकय्या इषवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्त्वस्मानुदेवा अवताहवेषु उद्दर्शयमगवन्नायुधानि सत्त्वनां मामकानां महागुंसि उद्वृत्रहन् वाजिनान्युद्रदानां जयतामेतु घोषः उपप्रेत जयता नरस्थिरा वस्सन्तु बाहवः इन्द्रो वस्यर्म यच्चत्वना दृश्या यदा सदा अवसृष्टा परापतशरव्ये ब्रह्मसगुंसिता गच्छामित्रान् प्रविशमैषान् कञ्चनोश्चिषः मर्माणि ते वर्मभिश्चादयामि सोमस्त्वा राजामृतेनाभिवस्ताम् उरोर्वरीयो वरिवस्ते अस्तु जयन्तं त्वामनुमदन्तु देवाः यत्र भाना सम्पतन्ति कुमारा विशिका इव इन्द्रो नस्तत्र वृत्रः विश्वः शर्म यच्छतु असुरा न जयन्तदप्रतिरदस्या प्रतिरदत्वं यदप्रतिरदं द्वितीयो होतान्वाः प्रत्येव तेन यजमानो भ्रातृव्याम् जयत्यदो अनभिजितमेवाभिजयति दशच्चं भवति दशा अक्षरा विराट् विराजेमौ लोको विधृता वनयोर्लोकयोर्विधृत्या अदो दशा अक्षरा विराडन्नं विराट् विराज्येवान्नाद्ये प्रतितिष्ठत्यस दिववा अन्तरिक्षमन्तरिक्षमिवाग्निद्रमाग्निद्रे ओ नमो भगवते रुद्राय आशुशुषाणो अप्रतिरधं कवचायम् प्रतिपूरुषमेककपाला निर्वपत्येकमतिरिक्तय्यावन्तो गृह्या आस्मस्तेभ्यः कमकरं पशूनागुं शर्माचि शर्म यजमानस्य शर्म मे यच्चैक एव रुद्रो न द्वितीयायतस्तम् आकुस्ते रुद्रपशुस्तञ्जुषस्त्वेषसे रुद्रभागः सहस्वस्राम्बिकया तञ्जुषस्वम् भेषजङ्गवेश्वाय पुरुषाय भेषजमदो अस्मभ्यं भेषजगुं सुभेषज यदा सतीं सुगम्मेषाय मेष्या अव आम्बरुद्रमदिमह्यवदेवन्त्रयम्बकं यदान श्रेयसकरद्यदानो वस्य सकरद्यदान पशुमतकरद्यदानो व्यवसाय यातु त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतातु एष ते रुद्रभागस्तञ्जुजस्वतेनावसेन परो मूजवतो ते ह्यवतधन्वा पिनाकहस्तकृत्तिवासाः प्रतिपूरुषमेककपाला निर्वपति जाता एव प्रजा रुद्रान्निर्वदयते एकमतिरिक्तं जनिष्यमाना एव प्रजा रुद्रान्निर्वदयते एककपाला भवन्ति एकधैव रुद्रन्निर्वदयते नाभिघारयति यदभिघारयेतु
अन्तरवचारिणगुं रुद्रं कुर्यात् एकोल्मुखेन यन्ति तद्धि रुद्रस्य बाघधेयम् इमान् दिशयन्ति एषा वै रुद्रस्य दिको स्वायामेव दिशि रुद्रं निर्वदयते रुद्रो वा अपसुकाया आहुत्यै नातिष्ठताम् असौ ते पशुरिति निर्दिशेध्यं स्यात् असौ ते पशुरिति निर्दिशेध्यं स्यात् यमेव द्वेष्ठीं तमस्मै पशुर्निर्दिशति यदि न द्विष्यात् आकुस्ते पशुरिति ब्रूयात् न ग्राम्यान् पशून् हिनस्ति नारण्यान् चतुष्पदे जुहोति एष वा अग्निना षड्भीषो नाम अग्निवत्येव जुहूति मध्यमेन पर्णेन जुहूति सृग्वेषाम् अधो खलु अन्तमेनैव होतव्यम् अन्तत एव रुद्रं निर्वदयते एष ते रुद्रभागस्तञ्जुजस्वम् एष ते रुद्रभागः सहस्वस्राम्भिकयेत्याहां शरद्वा अस्याम्भिका स्वसां तया वा एष हिनस्तीं यगुं हिनस्तीं तयैवैनगुं सहशमयतीं भेषजङ्गव इत्याहां यावन्त एव ग्राम्याः पशवः तेभ्यो भेषजं करोतीम् अवाम्बरुद्रमतिमहीत्याहाम् आशिषमेवैतामाश आस्ते त्र्यम्बकैयजामह इत्याहां मृत्योर्मुक्षीयमामृतादिति वा वै तदाहाम् उत्किरन्तीं भगस्य लेप्सन्ते मूते कृत्वा सजन्तीं यदा जनय्यते वसङ्करोतीं तादृगेव ततो एष ते रुद्रभाग इत्याह निरवत्यै अप्रतीक्षमायन्तीम् अपः परिषिञ्चतीं रुद्रस्यान्तरहित्यै प्रवायेते एस्मान् लोकाच्यवन्ते ये त्र्यम्बकैश्चरन्तीम् आदित्यञ्चरुं पुनरेत्य निर्वपतीं यं वा अदितिः अस्यामेव प्रतितिष्ठन्तीम् ॐ नमो भगवते रुद्राय प्रतिपूरुषं बिभ्राडिति नेत्रत्रयाय वौषट् ॐ त्वमग्ने रुद्रो असुरो महो दिवस्त्वगुं सिद्धो मारुतं पृक्ष ईशिषे त्वं वातैररुणैर्यासि शङ्कयस्त्वं पूषा विदतपाशिनुत्मनाम् आवो राजानमध्वरस्य रुद्रगुं होतारगुं सत्ययजगुं रोदस्योः अग्निं पुरातनयित्नो रचित्ताद्धिरन्यरूपमवसे कृणुध्वम् अग्निर्होता निससादाय जीयानुपस्ते मातुः सुरभावुलोके युवा कविपुरनिष्ठरुता वा दत्ता कृष्णीनामुतमद्य युद्धः साध्वीमकद्देववीतिन्नो अद्य यज्ञस्य जिह्वामविधामगुह्याम् स आयुराघा सुरभिर्वसानो भद्रामकद्देवहूतिन्नो अध्याम् अक्रन्ददग्निस्तनयन्निवद्योः क्षामारेरिहद्वीरुदः समञ्जन् सद्यो जज्ञानो विहीमिद्दो अख्यदा रोदसी भानुना भात्यन्तः त्वे वसूनि पूर्वणीकहोतर्दोषावस्तोरेरिरे यज्ञियासः क्षामेव विश्वा भुवनानि यस्मिन् सगुं सौभगानि ददरे पावके तुभ्यन्ता अङ्गिरस्तम विश्वा सुक्षितय पृथकु अग्ने कामाय ये मिरे अस्यामतङ्कामग्ने तवोत्यस्याम रयुगुं रयुवः सुवीरम् अस्याम वाजमभिवाजयन्त्योऽस्यामद्युम्नमजराजरन्ते श्रेष्ठय्यविष्ठभारताग्ने द्युमन्तमाभराम् वसो पुरुस्पृहगुं रयिं सस्वितानस्तन्यतो रोचनस्ता अजरेभिर्नाणदद्धिर्यविष्ठः यः पावकपुरुतमः पुरूणि प्रदोण्यग्निरनुयाति भर्वन्नो आयुष्टे विश्वतो धददयमग्निर्वरेण्यः पुनस्ते प्राण आयति परायक्ष्मगुं सुवामिते आयुर्दा अग्नेह विशोषुषाणो घृतप्रतीको घृतयो निरेधिं घृतं पीत्वा मधुचारुगव्यं पितेव पुत्रमभिरक्षिताधिमं तस्मै ते प्रतिहर्यते जातवेदो विचर्षणे अग्ने जनामि सुष्ठितिं दिवस्प्रतिप्रथमं जज्ञे अग्निरस्मद्वितीयं परिजातवेदाः तृतीयमप्सु नृमणा अजस्रमिन्धानयेनं जरते स्वाधीः शुचिपावकवन्द्योऽग्ने बृहद्विरोचसे त्वङ्घृते भुराहुतः दृशानो रुक्मवर्यावद्यौ दुर्दर्शमायुश्रिये रुचाणः
अग्निरमृतो अभवद्वयोभिर्यदेनं द्यौरजनयः सुरेताः आयदिसे नृपतिं तेज आनुःसुचिरेतो निषक्तं द्यौरभीके अग्निस्सर्दमणवद्यैयुवानग्स्वाधियं जनयः सोदयच्च स तेजीयसा मनसा त्वोत उत शिक्षस्वपत्यस्य शिक्षोः अग्नेरायो नृतमस्य प्रभूतौ भूयामते सुष्ठुतयश्च वस्वः अग्ने सहन्तमामरद्युम्नः सप्रासहारयिं विश्वायच्चर्षणीरभ्यासा वाजेषु सा सहतु तमग्ने पृतना सहगुं रयुगुं सहस्व आभरां त्वगुं हि सत्यो अद्भुतो दाता वायस्य गोमतः वक्षान्नाय वशान्नाय सोमपृष्ठाय वेदसे सोमैर्विधेयमाग्नये वद्माहि सोनो अस्यद्मसद्वाचक्रे अग्निर्जन्साज्यमान्नं सत्वन्नवोर्जसनवोर्जन्धाराजेवजेर्वृक्षेक्षेष्यन्तः अग्न आयोगुंसि पवस आसुवोर्जमि सञ्चनः आरे भादस्वदुच्चुनाम् अग्ने पवस्वस्वप अस्मे वच्छस्सु वीर्यं ददत्पोषगुं रयिं मयीं अग्ने पावकरोचिषा मन्द्रया देवजिह्वया आदेवान् वक्षियक्षिषां सनपावकदीरिवोऽग्ने देवागुं इहावहाम् उपयज्ञगुं हविश्चनः अग्निः शुचिव्रततमः शुचिर्विप्रः शुचिकविः शुचिरोचत आहुतः उदग्ने शुचयस्तव शुक्राभ्राजन्त ईरते तव ज्योतिगुष्यच्चयः ॐ त्वमग्ने रुद्रो असुरो महोधिपः त्वगुं सद्दो मारुतं पृक्षयीशिषे त्वं वातैररुणैर्यासि सङ्गयः त्वं पूषा विदतपाशिनुत्मनां देवा देवेषु श्रयध्वं प्रथमा द्वितीयेषु श्रयध्वं द्वितीया तृतीयेषु श्रयध्वं तृतीया चतुर्देषु श्रयध्वं चतुर्दा पञ्चमेषु श्रयध्वं पञ्चमा षष्ठेषु श्रयध्वं षष्ठा सप्तमेषु श्रयध्वं सप्तमा अष्टमेषु श्रयध्वं अष्टमा नवमेषु श्रयध्वं नवमा दशमेषु श्रयध्वं दशमा एकादशेषु श्रयध्वं एकादशा द्वादशेषु श्रयध्वं द्वादशा त्रयोदशेषु श्रयध्वं त्रयोदशा चतुर्दशेषु श्रयध्वं चतुर्दशा पञ्चदशेषु श्रयध्वं पञ्चदशा षोडशेषु श्रयध्वं षोडशा सप्तदशेषु श्रयध्वं सप्तदशा अष्टादशेषु श्रयध्वं अष्टादशा एकान्नविगुंसेषु श्रयध्वं एकान्नविगुंसा विगुंसेषु श्रयध्वं विगुंसा एकविगुंसेषु श्रयध्वं एकविगुंसा द्वाविगुंसेषु श्रयध्वं द्वाविगुंसा त्रयोविगुंसेषु श्रयध्वं त्रयोविगुंसा चतुर्विगुंसेषु श्रयध्वं चतुर्विगुंसा पञ्चविगुंसेषु श्रयध्वं पञ्चविगुंसा षड्विगुंसेषु श्रयध्वं षड्विगुंसा सप्तविगुंसेषु श्रयध्वं सप्तविगुंसा अष्टाविगुंसेषु श्रयध्वं अष्टाविगुंसा एकान्नत्रिगुंसेषु श्रयध्वं एकान्नत्रिगुंसास्त्रिगुंसेषु श्रयध्वं त्रिगुंसा एकत्रिगुंसेषु श्रयध्वं एकत्रिगुंसा द्वात्रिगुंसेषु श्रयध्वं द्वात्रिगुंसा त्रयस्त्रिगुंसेषु श्रयध्वं देवा आस्त्रिरेकादशास्त्रस्त्रयस्त्रिगुंसाः उत्तरे भवताम् उत्तरवत्मानवुत्तरसत्त्वानः यत्काम इदं जुहोमि तन्मे समृध्यतां वयुग्गस्यामपतयोरयीनाम् ॐ भूर्भुवस्व स्वाहा ॐ नमो भगवते रुद्राय त्वमग्ने शतरुद्रेयम् इति अस्त्राय पटो ॐ भूर्भुवस्सुवरोमिति दिग्बन्धः ॐ हगुंसुषद्वसुरन्तरिक्षसद्धोता वेदि सदतिधुर्धुरो न सतो नुसद्वरसदृतसब्जोमसदब्जा गोजारुतजा अद्रिजारुतं बृहतो प्रतद्विष्णुस्तवते वीर्यायां मृगो न भीमकुचरो गिरिष्ठाः यस्योर्षुस्त्रिषु विक्रमणेषु अधिक्षयन्ति भुवनानि विश्वां त्रयम्बकैजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतातु तस्सवितुर्वृणीमहे वयं देवस्य भोजनं श्रेष्ठगुं सर्वधातमं तुरम्भगस्य धीमहि विष्णुर्योनिं कल्पयतु त्वष्टा रूपाणि पिगुंसतु आशिञ्चतु प्रजापतिः धाता गर्भं ददातु ते
ॐ हिरण्यगर्भः समवर्तताघ्रे भूतस्य जातः पतिरेक आसीत् सदाधारपृथिवीं द्यामुते मां कस्मै देवाय हविषा विधेमाम् उरसा नमः। ॐ यः प्राणतो निमिषतो महित्वैकयद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेमाम् शिरसा नमः। ॐ ब्रह्मयज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरुसो वेन आवह सबुद्धिया उपमा अस्य विष्ठा सतश्च योनिमशतश्च विवहां दृष्ट्या नमः। ॐ महिध्यौ पृथिवी च न इमै यज्ञं मिमिक्षतां पिपृतान्नो भरीमभिः मनसा नमः। ॐ उपस्वासय पृथिवीमुतध्यां पुरुत्रा ते मनुतां विष्टितं जगतो सदुन्दुबे सजोरिन्द्रेण देवैर्दूराद्धवीयो अपसेदशत्रूणो वचसा नमः। ॐ अग्नेनय सुपधाराये अस्मान् विश्वानि देववयुनानि विद्वान् योद्यस्मज्जुहुराणमेनो भूयिष्ठान्ते नमभुक्तिं विधेमां पद्भ्या नमः। ॐ याते अग्ने रुद्रयातनोस्तया नः पाहि तस्या आस्ते स्वाहा याते अग्ने यासया रजासया हरासया तनुर्वर्षिष्ठा गह्वरेष्ठोग्रं वचो अपावधीं त्वेषं वचो अपावधीगुं स्वाहा कराभ्या नमः। ॐ इमै यमप्रस्तरमाहि सेधाङ्गिरोभिप्युत्रुभिः संविधानः आत्वा मन्त्रा कविशस्ता वहन्त्वेनाराजन् हविषा मादयस्व कर्णाभ्या नमः। उरसा शिरसा दृष्ट्या मनसा वचसा तथा पद्भ्यां कराभ्यां कर्णाभ्यां प्रणामोऽष्टाङ्गमुच्यते। ॐ शान्तिः शान्तिः शान्तिः।